Are you staying here till? कियत् मनोरञ्जनम् आरम्भस्तर छात्राः स्वयमेव रूपकस्य निर्माणं कृतवन्तः इति बहु प्रशंसनीयाः खलु। ते एव निर्माणं कृतवन्तः वा? अतीव प्रशंसनीयः। तेषां साहाय्येन वयं तु कुम्भमेलां गतवन्तः। अधुना देवीनां दर्शनम् आवश्यकं खलु। तस्य कृते किं कुर्मः? चिन्ता मास्तु भगिनी, तदर्थं तृतीयस्तरछात्राः संस्कृतेन सर्वमङ्गलम् इति रूपकं प्रदर्शयन्ति। अस्तु, पश्यामः। तस्मात् पूर्वम् अत्र बालकाः कृपया तूष्णीं भवन्तु। बालकाः तूष्णीं भवन्तु, कोलाहलं मा कुर्वन्तु। तूष्णीं। सखी जन्मदिनस्य शुभाशयाः। हरि ओं सख्यं, जन्मदिनस्य शुभाशयाः। जन्मदिने किमपि विशेषम् आचरति किम्? धन्यास्मि सख्यौ, अद्य मम पिता $1,000 उपायनरूपेण दत्तवान्। अहो, भवत्याः भाग्यं। सत्यं, भवत्याः भाग्यमेव। नूतन वस्त्रं वा आभरणं वा न तु दूरवाणीं वा किं क्रीणासि?
तत्र एव समस्या। का समस्या? धनस्य उपयोगः कथं भवेत् इति नियमः उक्तः। कः नियमः? तस्मात् धनात् बहुकालं बहुजनानां लाभः भवेत् इति नियमः। अतः एव चिन्तयन्ती अस्मि। अहं जानामि, किन्तु कथाम् एकां वदामि। सम्यक्, कथा मह्यं रोचते। मह्यम् अपि रोचते। वदतु वदतु। एकदा पार्वती, लक्ष्मी, सरस्वती च भूलोके मिलन्ति। अस्मिन् भूलोके सर्वे माम् एव इच्छन्ति। धनमेव प्राधान्यं। धनस्य पुरतः सम्राटपि नमति। धनं विना किमपि न साध्यम्। न लक्ष्मी, चोराः धनस्य अपहरणं कुर्वन्ति चेत् धनिकः अपि निर्धनः भवति किल। धनस्य रक्षणाय शक्तिः आवश्यकी। अतः शक्तिः एव मुख्या। न भगिन्यो, भवत्योः विस्मरतः। बुद्धिं विना धनस्य व्यर्थं भवति। बुद्धिं विना शक्त्याः दुरुपयोगः भवति। अतः बुद्धिः एव मुख्या। किमर्थम् अस्माकं मध्ये वादविवादः? अत्र भूलोके परीक्षां कृत्वा निश्चयं कुर्मः। अस्तु, अहम् अङ्गीकरोमि। अहम् अपि अङ्गीकरोमि। हन्ता मम व्यापारे नष्टः जातः। ऋणदातारः मां सर्वदा पीडयन्ति। गृहे भोजनार्थमपि किमपि नास्ति। किं करोमि? हे लक्ष्मी, नमस्तेऽस्तु महामाये, श्रीपीठेश्वरपूजिते, शङ्खचक्रगदाहस्ते, महालक्ष्मी नमोऽस्तुते। दयां करोतु देवी, माम् अनुगृह्णातु। पश्यताम्, एषः व्यापारी मम पूजा एव करोति। तत्र गच्छामि। हे व्यापारी। अहो, सत्यं किं? साक्षात् लक्ष्मी आगता। कृपां करोतु देवी, धनं विना जीवनं दुर्लभम्। आम्, जानामि। एतत् स्वीकरोतु। सुखी भव। आहा, वज्रहारं। लक्ष्मीकटाक्षः अस्ति चेत् किं न साध्यम्। सर्वे निर्गच्छन्तु। महाधनिकः अहम् आगच्छन् अस्मि। पूर्वं मल्लयुद्धविजेता आसन्, किन्तु अधुना गन्तुमपि शक्तिः नास्ति। दयां करोतु हे पार्वती, दयां करोतु। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। कृपां करोतु देवी, माम् अनुगृह्णातु। पश्यतां भगिन्यौ, एषः मल्लयुद्धवीरः मम पूजाम् एव करोति। तत्र गच्छामि। हे वीरा। अहो, आश्चर्यं। स्वप्नं पश्यामि किं? पार्वती साक्षात् आगता।
कृपां करोतु देवी शक्तिं विना जीवनं दुर्लभम् आं जानामि एतं दण्डं स्वीकरोतु सुखी भव आहा शक्तिदण्डः पार्वती कटाक्षः अस्ति चेत् किं न साध्यं महावीरः आगच्छन् अस्मि सर्वे निर्गच्छन्तु स्वयमेव संस्कृतं पठितुं प्रयत्नं करोमि किन्तु काठिन्यं वर्तते कथम् आरम्भः करणीयः इति न जानामि हे सरस्वती मम साहाय्यं करोतु सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पश्यतां भगिन्यौ एषः विपटिषुः मम पूजाम् एव करोति तत्र गच्छामि हे पुत्र संस्कृतस्य प्रभावः सरस्वती देवी साक्षात् आगता कृपां करोतु देवी बुद्धिं विना जीवनं कष्टम् आं जानामि एतत् पुस्तकं स्वीकरोतु सुखी भव आहा अभ्यासपुस्तकं सरस्वती कटाक्षः अस्ति चेत् किं न साध्यं सम्यक् पठित्वा सर्वत्र संस्कृतस्य प्रचारं करोमि अहो धनेन को लाभः भोः भवान् किं वदति देवी भवत्याः कृपया धनमस्ति किन्तु धनस्य रक्षणाय शक्तिः आवश्यकी अपि च मम दुर्बुद्ध्या कोऽपि मां न इच्छति अहो शक्त्या कः लाभः अरे अरे भवान् किं वदति देवी भवत्याः कृपया शक्तिः अस्ति किन्तु शक्तिवर्धनाय धनम् आवश्यकम् अपि च मम दुर्बुद्ध्या कोऽपि मां न इच्छति अहो बुद्ध्या कः लाभः भवान् अपि एवं वदति देवी भवत्याः कृपया सद्बुद्धिं प्राप्तवान् संस्कृतं पठितवान् किन्तु संस्कृतस्य प्रसाराय धनम् आवश्यकं शक्तिः अपि आवश्यकी तर्हि धनस्य सदुपयोगाय भवत्योः अनुग्रहं मुख्यम् आं धनं विना बुद्धिं विना च शक्तिः नाशाय एव आं भवत्योः सद्बुद्ध्या विना प्रचारं नैव साध्यम् तर्हि धनस्य सदुपयोगाय सरस्वत्याः लक्ष्म्याः पार्वत्याः च अनुग्रहः आवश्यकः चिन्ता मास्तु भोः मम समीपे धनमस्ति अहं तव साहाय्यं करोमि मम समीपे शक्तिः अस्ति अहमपि तव साहाय्यं करोमि उत्तमं भवन्तः मिलित्वा कार्यं कुर्वन्ति चेत् निश्चयेन सफलमेव सत्कार्यस्य सफलं संसारस्य सन्तोषाय भवति यत्र संस्कृतस्य व्याप्तिः भवति तत्र अस्माकं तिसॄणाम् अनुग्रहः भवति
अधुना $1,000 किं करणीयम् इति ज्ञातं वा? आम्, देवीनाम् अनुग्रहेण मम समीपे बुद्धिः, शक्तिः, धनं च सन्ति। अपि च संस्कृतप्रचारेण संस्कृत्याः पोषणं भवति। तस्मात् सर्वे जनाः सदा सुखिनः भवन्ति। अतः संस्कृतभारती संस्थायै धनं ददामि। जयतु संस्कृतम्। जयतु संस्कृतम्।